श्री गायत्री अष्टकम् अनुष्टुप् छन्दस्सु गायन चिरञ्जीवी तेजस् कण्णन्। तपोनुष्ठानसन्तुष्टां विश्वामित्रवरप्रदां गायत्रीं नौमि सावित्रीं धीदात्रीं प्रणवात्मिकां सहस्रदलपद्मस्थां मातरं ज्ञानरूपिणीं गायत्रीं नौमि सावित्रीं सावित्रीं श्रुतवत्सलां पञ्चवर्णमुखीं देवीं परमार्थप्रदायिनीं गायत्रीं नौमि सावित्रीं जनित्रीं द्विजपूजितां पञ्चाननां पवित्राङ्घ्रिं परब्रह्मस्वरूपिणीं गायत्रीं नौमि सावित्रीं सुदात्रीं गरुडासनां चतुर्विंशतिवर्णस्थाम् उत्कृष्टमन्त्ररूपिणीं गायत्रीं नौमि सावित्रीं त्रिकालध्येयरूपिणीं हंसारूढां सदाराध्यां सरस्वतीं सदाश्रयां गायत्रीं नौमि सावित्रीं त्रिस्वरां वेदमातरम् जपपारायणप्रीतां धीप्रचोदनकारिणीं गायत्रीं नौमि सावित्रीं ब्राह्मण्यसिद्धिदायिनीं ज्ञानसवितृसङ्काशां ममाध्यासविनाशिनीं गायत्रीं नौमि सावित्रीं संसारार्णवतारिणीं श्रीगायत्री अष्टकं भक्त्या समर्पयामि मुक्तिदे नागराजनताराध्ये गायत्री पाहि सर्वदा, गायत्री पाहि सर्वदा, गायत्री पाहि सर्वदा, गायत्री पाहि सर्वदा।